कर्णाटवङ्गमुखजानपदैः सुसेव्या देवि प्रणौमि तव योग्यसुतो भवेयम्। सर्वे भवन्तु सुखिनश्च निरामयाश्च सर्वेऽपि सौहृदयुताः प्रतिवेशिनः स्युः। भद्राणि यन्तु परितः सुसमृद्धिरस्तु मातुर्जयोस्तु वसुधैव कुटुम्बकं स्यात्। अनन्तरम् इदानीं देशे प्रचलति कस्यचिद् विधेः निष्कासनं, कस्यचिद् विधेः आनयनं, तद्विषये जनानां या प्रतिक्रिया वर्तते तत्सर्वं सूच्यरूपेण अहं कालिङ्गमर्दन कवितया आनेतुं प्रयत्नः कृतः। तद् प्रस्तौमि अत्र। आरम्भे शिखरिण्यां कदाचित् कालिन्दी तटविटपिषु क्रीडनरताः